विष्टम्भो दिवो दिवो विष्टम्भो विष्टम्भो दिवो धरुणो धरुणो दिवो विष्टम्भो विष्टम्भो दिवो धरुणः विष्टम्भ इति विस्तम्भः दिवो धरुणो धरुणो दिवो दिवो धरुणः पृथिव्याः पृथिव्या धरुणो दिवो दिवो धरुणः पृथिव्याः धरुणः पृथिव्याः पृथिव्या धरुणो धरुणः पृथिव्या अस्यास्य पृथिव्या धरुणो धरुणः पृथिव्या अस्या पृथिव्या अस्यास्य पृथिव्या पृथिव्या अस्येषानेषानास्य पृथिव्या पृथिव्या अस्येषाना अस्येषानेषानास्यास्येषाना जगतो जगतलीशानास्यास्येषाना जगतः ईशाना जगतो जगत ईशानेशाना जगतो विष्णुपत्नी विष्णुपत्नी जगत ईशानेशाना जगतो विष्णुपत्नी जगतो विष्णुपत्नी विष्णुपत्नी जगतो जगतो विष्णुपत्नी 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 विश्वव्यचा इषयन्ति इषयन्ति विश्वव्यचा विश्वव्यचा इषयन्ति सुभूतिः सुभूतिः इषयन्ति विश्वव्यचा विश्वव्यचा इषयन्ति सुभूतिः विश्वव्यचा इति विश्वव्यचाः इषयन्ति सुभूतिः सुभूतिरिषयन्ति इषयन्ति सुभूतिः शिवा शिवा सुभूतिरिषयन्ति इषयन्ति सुभूतिः शिवा सुभूतिः शिवा शिवा सुभूतिः सुभूतिः शिवा नो नः शिवा सुभूतिः सुभूतिः शिवा नः सुभूतिरिति सुभूतिः शिवा नो नः शिवा शिवा नो अस्त्वस्तु नः शिवा शिवा नो अस्तु नो अस्त्वस्तु नो नो अस्त्वदितिरदितिरस्तु नो नो अस्त्वदितिः अस्त्वदितिरदितिरस्त्वस्त्वदितिरुपस्थ उपस्थे अदितिरस्त्वस्त्वदितिरुपस्थे अदितिरुपस्थ उपस्थे अदितिरदितिरुपस्थे उपस्थयत्युपस्थे विष्टम्भो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी विश्वव्यचा इषयन्ति सुभूतिः शिवा नो अस्त्वदितिरुपस्थे